कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते नवमस्कन्धे अथ चतुर्थोऽध्यायः। श्रीशुक उवाच नाभागो नवगापत्यं यं ततं भ्रातरः कविं यविष्टं व्यभजन्दायं ब्रह्मचारिणमागतं भ्रातरो भाङ्क्तिं मह्यं भजाम पितरं तव त्वां ममार्यास्तथा भाङ्क्षुर्मा पुत्रकददादृताः इमे अङ्गिरसो सत्रम् आसतेद्यशु मेधसः षष्ठम् उपेत्याह कवे मुह्यन्ति कर्मणि तास्त्वं संशयसूक्ते द्वे वैश्वदेवे महात्मनः त्वेस्ते सर्वयन्तो धनं सत्र परिशेषितमात्मनः दास्यन्ति तेऽथ तान् गच्छ तथा स कृतवान् यथा तस्मै दत्त्वा ययुस्वर्गं ते सत्र परिशेषितं तं कश्चित् स्वीकरिष्यन्तं पुरुषः कृष्णदर्शनः उवाचोत्तरतो भीत्य ममेदं वास्तुकं वशु ममेद ऋषिभिर्दत्तम् इति तर्हि स्म मानवः श्यान्नौ ते पितरि प्रश्नः पृष्टवान् पितरं तथा यज्ञवास्तुगतं सर्वम् उच्छिष्टं ऋषयः क्वचित् चक्रुर्विभागं रुद्राय स देवः सर्वमर्हति नाभागस्तं प्रणम्याह तवीश किल वास्तुकम् इत्याह मे पिता ब्रह्म शिरसा त्वां प्रसादये यत्ते पिता वदद्धर्मं त्वं च सत्यं प्रभाससे ददामि ते मन्त्रदशे ज्ञानं ब्रह्म सनातनं गृहाण द्रविणं दत्तं मत्सत्रे परिशेषितम् इत्युक्त्वान्तर्हितो रुद्रो भगवान् सत्यवत्सलः य एतत् संस्मरेत् प्रातः सायं च सुसमाहितः कविर्भवति मन्त्रज्ञो गतिं चैव तथात्मनः नाभागादम्बरीशोभून् महाभागवतकृति नास्पृशद्ब्रह्मशापोऽपि यं न प्रतिहतः क्वचित् राजोवाच भगवश्रोतुमिच्छामि राजर्षे तस्य धीमतः न प्राभूद्यत्र निर्मुक्तो ब्रह्मदण्डो दुरत्ययः श्रीशुक उवाच अम्बरीशो महाभाग सप्तद्वीपवतीं महीम् अव्यां च श्रियं लब्ध्वा विभवं चातुलं भुवि मेनेति दुर्लभं पुंसां सर्वं तत्स्वप्नसंस्तुतं विद्वान् विभवनिर्वाणं तमो विशति यत्पुमान् वासुदेवे भगवति तद्भक्तेषु च साधुषु प्राप्तो भावं परं विश्वं येनेदं लोष्टवस्मृतम् स वै मनः कृष्णपदारविन्दयोर्वचांसि वैकुण्ठगुणानुवर्णने करौ हरेर्मन्दिरमार्जनादिषु श्रुतिं चकाराच्युतसत्कथोदये मुकुन्दलिङ्गालयदर्शने दृशौ तद्भृत्य गात्रस्पर्शिङ्गसङ्गं घ्राणं च तत्पादसरोजसौरभे श्रीमत्तुलस्यारसनां तदर्पिते पादौ हरे क्षेत्रपदानुसर्पणे शिरो हृषिकेशपदाभिवन्दने कामं च दास्येन तु कामकाम्यया यथोत्तमश्लोकजनाश्रया रतिः एवं सदा कर्मकलापमात्मनः परेदि यज्ञे भगवत्यधोक्षजे सर्वात्मभावं विदधन्महीमिमां तन्निष्टविप्राविहितः ससासः ईजेष्वमेधेदधियज्ञमीश्वरं महाविभूत्योपचिताङ्गदक्षिणैः ततेर्वशिष्टासितगौतमादिभिर्धन्वन्यभिस्त्रोतमसौ सरस्वतीम् यस्य क्रतुषु गीर्वाणे सदस्यारित्वजो जनाः तुल्यरूपाश्चानिमिषा प्रदश्यन्त सुवाससः स्वर्गो न प्रार्थितो यस्य मनुजैरमरप्रियः षण्वद्भिरुपगायद्भिरुत्तमश्लोकचेष्टितं समध्ययन्ते तान् कामाः स्वराज्यपरिभाविता दुर्लभानापि सिद्धानां
मुकुन्दं हृदि पश्यतः स इत्थं भक्तियोगेन तपोयुक्तेन पार्थिवः स्वधर्मेण हरिं प्रीणन् शङ्गान् सर्वांश्च निर्जहो गृहेषु दारेषु सुतेषु बन्धुषु द्विपोत्तमस्यन्दनवाजिपत्तिषु अक्षय्यरत्नाभरणायुधादिषु अनन्तकोशेष्वकरोदसन्मतिम् तस्माददाधरिश्चक्रं प्रत्यनीकभयावहम् एकान्तभक्तिभावेन प्रीतो भृत्याभिरक्षणम् आराधयिषु कृष्णं महिष्यातुल्यशीलया युक्तः संवत्सरं वीरो दधार द्वादशी व्रतं व्रतान्ते कार्तिके मासि रात्रं समुपोषितः स्नात कदाचित् कालिन्द्यां हरिं मधुवनिर्चयत् महाभिषेकविधिना सर्वोपस्करसम्पदा अभिषिच्याम्बराङ्कल्पैर्गन्धमाल्यार्हणादिभिः तद्गतान्तरभावेन पूजयामाश केशवं ब्राह्मणाश्च महाभागान् सिद्धार्थानपि भक्तितः गवां रुक्मविषाणीनां रूप्याङ्ग्रीणां सुवाससां पयशीलवयोरूप वत्सोपस्करसम्पदां प्राहिणोत्सादुविप्रेभ्यो गृहेषु न्यर्बुदानि षट् भोजयित्वा द्विजानग्रे स्वादन्नं गुणवत्तमं लब्धकामैरनुज्ञातः कारणायोपचक्रमे तस्य तर्ह्यतिथि साक्षात् दुर्वासा भगवानभूत् तमानर्चातिथिं भूपः प्रत्युत्थानासनार्हणै ययाचेभ्यवहाराय पादमूलम् उपागतः प्रतिनन्द्य सदाद्यञ्चां कर्तुमावाश्यकं गतः निममज्ज बृहध्यायन् कालिन्दी सलिले शुभे मुहूर्तादावशिष्टायां द्वादश्यां पारणं प्रति चिन्तयामास धर्मज्ञो द्विजैस्तद्धर्मसङ्कटे ब्राह्मणातिक्रमे दोषो द्वादश्यां यदपारणे यत्कृत्वा साधु मे भूयात् अधर्मो वा न मा स्पृशेत् अम्बसा केवले नाथ करिष्ये व्रतपारणं प्राहुरभक्षणं विप्रा यशितं नाशितं च तत् इत्यपप्राश्य राजर्षे चिन्तयन् मनसाच्युतं प्रत्यचष्ट कुरुश्रेष्ठ द्विजागमनमेव सः दुर्वासा यमुनाकूलात् कृतावश्यक आगतः राज्ञा विनन्दितस्तस्य बुबुधे चेष्टितं धिया मन्युना प्रचलद्गात्रो भ्रुकुटीकुटिलाननः बुभुक्षितस्य सुतरां कृताञ्जलिमभाषत अहो अस्य नशंसस्य श्रियोन्मत्यस्य पश्यत धर्मव्यतिक्रमं विष्णोरभक्तस्येषमानिनः यो मामतिथिमायातम् आतिथ्येन निमन्त्र च अदत्वा भुक्तवांस्तस्य सद्यस्ते दर्शये फलम् एवं ब्रुवाण उत्कृत्य जटां रोषविदीपितः तया सह निर्ममे तस्मै कृत्यां कालानलोपमां तामापतन्तीं ज्वलतीम् असिहस्तां पदा भुवं द्वीपयन्तीं समुद्वीक्ष्य न चचाल पदान्नपः प्राग्दृष्टं मृत्यरक्षायां पुरुषेण महात्मना ददाह कृत्यां तां चक्रं क्रुद्धा हिमिव पावकः तदविद्रवदुद्वीक्ष्य स्वप्रयासं च निष्फलं दुर्वासादुद्रुवे भीतो दिक्षु प्राणपरीप्सया तमन्मधावद्भगवद्रथाङ्गं दावाग्निरद्धूतशिखो यथाहिं तथानुशक्तं मुनिरीक्षमाणो गुहां विविक्षो प्रससारमेरो दशो नवक्ष्मां विवरान् समुद्रान् लोकान् सपालांस्त्रिदिवं गतश्च यतो यतो धावति तत्र तत्र सुदर्शनं दुःस्पृशं ददर्श अलब्धनाथ स यदा कुतश्चित् सन्त्रस्तचित्तो रणमेषमाणः देवं विरञ्चं समगाद्विधात स्त्राय्यात्मयोने जिततेजसो मां ब्रह्मोवाच स्थानं मदीयं सह विश्वमेतत् क्रीडावसाने द्व्यपरार्धसङ्गे भ्रूभङ्गमात्रेण हि सन्धिदक्षो कालात्मनो यस्य तिरो भविष्यति अहं भवो दक्षभृगुप्रधाना
प्रजेश भूतेश सुरेश मुख्याः सर्वे वयं यन्नियमं प्रपन्ना मूर्ध्यन्पितं लोकहितं वहामः। प्रत्याख्यातो विरञ्चेन विष्णुचक्रोपतापितः दुर्वासा शरणं यातः सर्वं कैलासवासिनं। श्रीरुद्र उवाच वयं न तात प्रभवामभूम्नि यस्मिन् परिण्येऽप्यजीवकोशाः भवन्ति काले न भवन्ति हीदृशा सहस्रतो यत्र वयं भ्रमामः। अहं सनत्कुमारश्च नारदो भगवानजः कपिलोपान्तरतमो देवलो धर्म आशुरिः मरीचि प्रमुखाश्चान्ये सिद्धेशा पारदर्शनाः विदाम न वयं सर्वे यन्मायां मायया वृताः। तस्य विश्वेश्वरस्येदं शस्त्रं दुर्विषहं हिनः तमेव शरणं याहि हरिस्तेषं विधास्यति। ततो निराशो दुर्वासा पदं भगवतो ययौ वैकुण्ठाख्यं यदद्यास्ते श्रीनिवास श्रिया सह सन्दह्यमानो जितसहस्रवर्णिना तत्पादमूले पतितः स वै पथुः अहाच्युतानन्तसदीप्सितः प्रभो कृतागसम्मावहि विश्वभावन। अजानता ते परमानुभावं कृतं मयाघं भवतः प्रियाणां विदेहि तस्यापचतिं विधातमुच्येत यन्यां युधते नारकोऽपि। श्रीभगवान् उवाच अहं भक्तपराधीनो स्वतन्त्र इव द्विज साधुभिर्ग्रस्तहृदयो भक्तैर्भक्तजनप्रियः नाहम् आत्मानमाशासे मद्भक्तैः साधुभिर्विना श्रियं चात्यन्तकिं ब्रह्मन् येषां गतिरहं परा ये दारागारपुत्राप्तान् प्राणान् वित्तमिमं परं हित्वा मां शरणं याता कथं तान् त्यक्तुमुत्सहे। मयि निर्बद्धहृदया साधव समदर्शना वशीकुर्वन्ति मां भक्त्या सस्त्रियः सत्पतिं यथा मत्सेवया प्रतीतं च सालोक्यादिचतुष्टयं नेच्छन्ति सेवया पूर्णाः कुतोऽन्यत्कालविद्रुतं। साधवो हृदयं मह्यं साधूनां हृदयं त्वहं मदन्यत्ते न जानन्ति नाहं तेभ्यो मनागपि। उपाय कथयिष्यामि तव विप्र शृणुष्व तत् अहं यात्मा विचारस्ते यतस्तं यातु वै भवान्। साधुषु प्रहितं तेज प्रहर्तु कुरुते शिवं तपोविद्या च विप्राणां निःश्रेयसकरे उभे ते एव दुर्विनीतस्य कल्पेते कर्तुरन्यथा। ब्रह्मस्तद्गच्छ भद्रं ते नाभागतनयं नृपं क्षमापय महाभागं ततो शान्तिर्भविष्यति। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमे स्कन्धे अम्बरीषचरिते चतुर्थोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।